वेङ्कटपतेर्विष्णो परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्. ಓಂ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮೀ ನಮಃ. ಲಕ್ಷ್ಮೀಂ ಕ್ಷೀರಸಮುದ್ರರಾಜತನಯಾಂ ಶ್ರೀರಂಗಧಾಮೇಶ್ವರೀಂ ದಾಸೀಭೂತಸಮಸ್ತದೇವವನಿತಾಂ ಲೋಕೈಕದೀಪಾಂಕುರಾಂ ಶ್ರೀಮನ್ಮಂತಕಟಾಕ್ಷಲಬ್ಧವಿಭವ ಬ್ರಹ್ಮೇಂದ್ರ ಗಂಗಾಧರಾಂ ತ್ವಾಂ ತ್ರೈலோக்கியகுடும்பினீம் சரசிஜாம் வந்தே முகுந்த பிரியாம் என்று அந்த திருச்சானூர் பத்மாவதி தாயாரை சேவித்துக்கொண்டு இன்றைய கல்யாண உற்சவத்தின் நேரடி ஒளிபரப்பின் வர்ணனையாளர் திருமதி ஏ. அருணா. இதோ பக்தர்களே, வெள்ளிக்கிழமை மாசி மாதம் 22வது நாள், ஹஸ்தம் நட்சத்திரம், திருத்தியை திதியுடன் கூடிய இந்த நாளிலே பத்மாவதி தாயாருடைய திருக்கல்யாண மகோத்சவத்தை நேரடி ஒளிபரப்பில் சேவித்து கொண்டிருக்கிறோம். இந்த விசேஷமான நன்னாளிலே இதோ ஸ்ரீனிவாசனை கூட சேவிக்கலாம். அந்த பத்மாவதி தாயாரை திருமணம் செய்து கொள்வதற்காக இங்கே அவர் காத்து கொண்டிருக்கிறார். ஓம் ஸ்ரீ பத்மாவதியை நமஹா என்று. லக்ஷ்மியும் பிருகு மகர்ஷியாக அவதரிக்கிறாள். அதனால் அவளுக்கு பார்கவி லோகஜனனி என்றும் புகழப்பட்டது. அப்படிப்பட்ட அந்த லோகஜனனி என்பவள்தான் இங்கே பத்மாவதியாக அவிர்பவித்து திருச்சானூரிலே கொலுவீற்றிருக்கும் அந்த தாயாருடைய திருக்கல்யாண மகோத்சவத்திலே சங்கல்ப மந்திரங்கள் முடிந்தது. அடுத்ததாக விஸ்வக்சேன் ஆராதனை சுத்தி புண்ணியா வாசனத்துடன் இந்த திருக்கல்யாண மகோத்சவத்தை நேரடி ஒளிபரப்பில் சேவித்து கொண்டிருக்கிறோம். லக்ஷ்மிக்கு க்ஷீரசமுத்திர ராஜதனயா என்றொரு பெயர். பார்க்கடலில் பிறந்தவள் என்று அர்த்தம். வால்மீகி ராமாயணத்தில் பாலகாண்டத்திலே லக்ஷ்மி பார்க்கடலில் நின்றும் பிறக்கும் வரலாறும் கூறப்பட்டுள்ளது. அப்படி மகாலட்சுமியாக அவதரித்தவள்தான் இங்கே பத்மாவதியாக திருச்சானூர் அந்த பத்ம சரோவரத்தில் அவிர்பவித்து பத்மாவதியாக எழுந்தருளி பக்தர்களை அருள் பாலித்து கொண்டிருக்கும் அந்த தாயாருடைய திருக்கல்யாண மகோத்சவம். பார்க்கடலை கடைந்த பொழுது முதலில் வந்த ஆலகால விஷத்தை அந்த பரமேஸ்வரன் உண்டு கண்டத்தில் நிறுத்தி கொண்டார். பின்னர் ஐராவதம், காமதேனு, அதன் பிறகு லக்ஷ்மி தோன்றினாள். அவள் தோன்றும் பொழுது மின்னல் போன்ற ஒளி திசைகள் தோறும் ஜலித்து அவள் அழகு எல்லோரையும் கவர்ந்தது. அவள் மகாவிஷ்ணுவிற்கே மாலையிட்டாள். பார்க்கடலை கடைந்தால் லக்ஷ்மி வருவாள் என்பது ஏன் என்றால் இதற்கும் ஒரு சரித்திரம் உண்டு. ராம லக்ஷ்மணர்களுக்கு விஸ்வாமித்திரர் கதை சொல்லுகிறார். யாவர்க்கும் தாயாகி அழகு தெய்வம் வைகுண்டத்திலே தன் பரிபூர்ண சௌந்தரியத்துடன் மகாலட்சுமியாக வீற்றிருக்கிறாள் அல்லவா. ஒரு வித்யாதர பெண் ஒரு சமயம் யாழ் கொண்டு இசை பாடி புகழ்ந்ததும் அந்த அழகு தேவி உற்சாகமாக தனது பூமாலை ஒன்றை கூந்தலிலிருந்து வெகுமானமாக கொடுத்தாளாம். அந்த மாலையை அவள் யாழிலேயே கட்டிக்கொண்டு வரும் வழியில் தூர்வாச மகரிஷியிடம் சமர்ப்பித்தாள். அந்த என் ஆளுடைய நாயகிக்கு இதை இசை எடுப்பவள் என்று அவளை மகரிஷி சேவித்தார். அந்த வித்யாதர ஸ்திரீக்கு மகரிஷியே வணங்கவே கூதுகாலம் அதிகரித்து விட்டதாம். உலகம் யாவையும் படைத்து அழித்து உண்டு உமிழ் ஒருவன் இலகு மார்பகத்திலிருந்து உயிர் யாவையும் ஈன்ற
திகை திலகவாள் நுதல் சென்னியில் சூடிய திரில் அலகில மாமுனி பெருகள் என்று அளித்தனள். அப்படி சர்வேஸ்வரனுடைய மார்பிலே இருந்து கொண்டு உயிர்களை எல்லாம் ஈன்றெடுக்கும் தாயாகிய அந்த அழகு தெய்வம் முடியின் சூட்டியிருந்த பொழுது அந்த மாலை அது. दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तुद्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः. श्रीगुरुभ्यो नमः. हरिः ओम्. यः वै पवमानानाम् अन्वारोह नित्यनो आरोहान् विद्वान् यजते अन्विति पवमानान् एति रोहति न पवमानेभ्यः अवेति छिद्यते. श्येनः असि गायत्र छन्द इति गायत्र छन्दाः अन्विति त्वा एति रभे स्वस्ति मा आसमिति पारय. सुपर्ण इति सुपर्णः असि त्रिष्टुप् छन्द इति त्रिष्टुप् छन्दाः अन्विति त्वा एति रभे स्वस्ति मा आसमिति पारय. सघा असि जगति छन्द इति जगति छन्दाः अन्विति त्वा एति रभे स्वस्ति मा समिति पारय इति आह एते. वै पवमानानाम् अन्वारोह इत्यनु आरोहाः तान् यः एवं विद्वान् यजते अन्विति पवमानान् एति रोहति न पवमानेभ्यः अवेति छिद्यते. यः वै पवमानस्य सन्ततिमिति सन्ततिं वेद सर्वम् आयुः एति न पुरा आयुषः प्रेति नीयते. पशुमानिति पशुमान् भवति विन्दते प्रजामिति प्रजां पवमानस्य ग्रहाः गृह्यन्ते. अथ वै अस्य एते अगृहीताः द्रोणकलश इति द्रोणकलशः आधवनीय इत्याधवनीयः पूतभृदिति पूतभृत् तान् यत् अगृहीत्वा उपाकुर्यादित्युपा आकुर्यात् पवमानं वीति छिन्द्यात् तं विच्छिद्यमानमिति विच्छिद्यमानम् अध्वर्योः प्राण इति प्राणः अनुवीति छिद्येत. उपयाम गृहीत इत्युपयाम गृहीतः असि. प्रजापतय इति प्रजापतये त्वा इति द्रोणकलशमिति द्रोणकलशम् अभीति वृषेत्. इंद्राय त्वा इति आधवनीयमित्या आधवनीयम् विश्वेभ्यः त्वा देवेभ्यः इति पूतभृतमिति पूतभृतं पवमानम् एव तत् समिति तनोति. सर्वम् आयुः एति न पुरा आयुषः प्रेति मीयते. पशुमानिति पशुमान् भवति विन्दते प्रजामिति प्रजाम्. त्रीणि वा सवनानि अथ तृतीयं सवनम् अवेति लुम्पन्ति अनगुंषु कुर्वन्तः उपागुंषुमित्युपा अगुंषुं हुत्वा. उपागुंषु पात्र इत्युपागुंषु पात्रे अगुंषुम् अवास्येत्यव अस्यातं. तृतीय सवन इति तृतीय सवने अपिसृज्येत्यपिसृज्य अभीति सुनुयात्. यत् आप्याययतीत्या आप्याययति तेन अगुंषुमदित्यगुंषुमत्. यत् अभिशुनोतीत्यभिशुनोति तेन ऋजीषि सत्पाणि एव तत् सवनानि. अगुंषुमन्तीत्यगुंषुमन्ति शुक्रवन्तीति शुक्रवन्ति. समावद्वीर्याणीति समावत् वीर्याणि करोति द्वौ. समुद्रौ वितताविति विततौ अजूर्यौ पर्यावर्तेते इति परि आवर्तेते. जठरा इव पादाः तयोः पश्यन्तः अतीति यन्ति अन्यम् अपश्यन्तः. सेतुना अतीति यन्ति अन्यं द्वे इति द्रधसि इति. सतति इति सातति वस्ते एकः केशी विश्वा भुवनानि विद्वान्.
तिरोधायेति तिरहाधाय एति असितं पसानः शुक्रम् एति दत्ते अनुहायेत्यनुहाय झार्यै देवाः वै यत् यज्ञे अकुर्वत तत् असुराः अकुर्वत ते देवाः एतं महायज्ञमिति महायज्ञम् अपश्यन् तम् अतन्वत अग्निहोत्रमित्यग्निहोत्रम् व्रतम् अकुर्वत तस्मात् द्विव्रत इति द्विव्रतः स्यात् द्विः अग्निहोत्रमित्यग्निहोत्रम् जुह्वति पौर्णमासमिति पौर्णमासं यज्ञम् अग्निशोमीयमित्यग्नि सोमीयम् पशुम् अकुर्वत दार्श्यं यज्ञम् आग्नेयं पशुम् अकुर्वत वैश्वदेवमिति वैश्वदेवम् प्रातः सवनमिति प्रातः सवनम् अकुर्वत वरुणप्रघासानिति वरुणप्रघासान् माध्यन्दिनं सवनम् साकमेधानिति साकमेधान् पितृयज्ञमिति पितृयज्ञं त्र्यम्बकानिति त्र्यम्बकान् तृतीयसवनमिति तृतीयसवनम् अकुर्वत तम् येषाम् असुराः यज्ञम् अन्ववाजिगागं सन्नित्यनो अवाजिगागं सन् तं न अन्ववायन्नित्यनो अवायन् ते अब्रुवन् अध्वर्तव्याः वै इमे देवाः अभूवन् इति तत् अध्वरस्य अध्वरत्वमित्यध्वरत्वम् ततः देवाः अभवन् परेति असुराः यः एवं विद्वान् सोमेन यजते भवति आत्मना परेति अस्य भ्रातृव्यः भवति परिभूरिति परिभूः अग्निं परिभूरिति परिभूः इन्द्रं परिभूरिति परिभूः विश्वान् देवान् परिभूरिति परिभूः मां सह ब्रह्मवर्चसेनेति ब्रह्मवर्चसेन सह नः पवस्व शं गवे एषं जनाय शं अर्वते शं राजन् ओषधीभ्य इत्योषधीभ्यः अच्छिन्नस्य ते रयिपत इति रयिपते सुवीर्यस्येति सुवीर्यस्य राजः पोषस्य ददितारः स्याम तस्य मे एरास्व तस्य ते भक्षीय तस्य ते इदम् उदिति मृजे प्राणायेति प्राणाय मे वर्चोद इति वर्चः दाः वर्चसे पवस्व अपानायेत्यपानाय व्यानायेति विअनाय वाचे दक्षक्रतुभ्यामिति दक्षक्रतुभ्यां चक्षुर्भ्यामिति चक्षुःभ्यां मे वर्चोदाविति वर्चः दौ वर्चसे पवेथां श्रोत्राय आत्मने अङ्गेभ्यः आयुषे वीर्याय विष्णोः इन्द्रस्य विश्वेषां देवानां जठरम् असि वर्चोदा इति वर्चः दाः मे वर्चसे पवस्व कः असि कः नाम कस्मै त्वा आकाय त्वा आयं त्वा सोमेन अतितृपं यं त्वा सोमेन अमीमदम् सुप्रजा इति सुप्रजाः प्रजयेति प्राजया भूयासम् सुवीर इति सुवीरः वीरैः सुवर्च इति सुवर्चाः वर्चसा सुपोष इति सुपोषः पोषैः विश्वेभ्यः मे रूपेभ्यः वर्चोदा इति वर्चः दाः वर्चसे पवस्व तस्य मे एरास्व तस्य ते भक्षीय तस्य ते इदम् उदिति मृजे बुभूषन् अवेति ईक्षेत एषः वै पात्रियः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिरिति प्रजापतिः तम् एव तर्पयति सः एनं तृप्तः भूत्या अभीति पवते ब्रह्मवर्चसकाम इति ब्रह्मवर्चसकामः अवेति ईक्षेत एषः वै पात्रियः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिरिति प्रजापतिः तम् एव तर्पयति सः एनं तृप्तः ब्रह्मवर्चसेनेति ब्रह्मवर्चसेन अभीति पवते आमयावी अवेति ईक्षेत एषः वै पात्रियः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिरिति प्रजापतिः तम् एव तर्पयति सः एनं तृप्तः आयुषा अभीति पवते अभिचरन्नित्यभिचरन् अवेति ईक्षेत एषः वै पात्रियः
प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिरिति प्रजापतिः तम् एव तर्पयति सः एनं तृप्तः प्राणापानाभ्यामिति प्राण अपानाभ्यां वाचः दक्षक्रतुभ्यामिति दक्षक्रतुभ्यां चक्षुर्भ्यामिति चक्षुर्भ्यां श्रोत्राभ्याम् आत्मनः अङ्गेभ्यः आयुषः अन्तः एति ताजक प्रेति धन्वति स्भ्यः स्वस्तिः विघन इति विघनः स्वस्तिः पर्षुः वेदिः परशुः नः स्वस्तिः यज्ञियाः यज्ञकृत इति यज्ञकृतः स्थाते मा अस्मिन् यज्ञे उपेति क्वयध्वम् उपेति मा द्यावा पृथिवी इति द्यावा पृथिवी क्वयेताम् उपेति आस्ताव इत्या आस्तावः कलशः सोमः अग्निः उपेति देवाः उपेति यज्ञः उपेति मा आहोत्र आह उपहव इत्युपहवे क्वयन्ताम् नमः अग्नये मखघ्न इति मखाघ्ने मखस्य मा आयशः अर्यात् इति आहवनीयमित्या आहवनीयम् उपेति तिष्ठते यज्ञः वै मखः यज्ञं वासः तत् अहन् तस्मै एव नमस्कृत्येति नमः कृत्य सतः प्रेति सर्पति आत्मनः अनार्त्यै नमः रुद्राय मखघ्न इति मखाघ्ने नमस्कृत्येति नमः कृत्या मा पाहि इति आग्नि इध्रमित्याग्नि इध्रं तस्मै एव नमस्कृत्येति नमः कृत्या सतः प्रेति सर्पति आत्मनः अनार्त्यै नमः इन्द्राय मखघ्न इति मखाघ्ने इन्द्रियं मे वीर्यं मा निरिति वधिः इति होत्रियम् आशिषमित्या आशिषम् एव एताम् एति शास्ते इन्द्रियस्य वीर्यस्य अनिर्घातायेत्यनिः घाताय याः वै देवता आह सदसि आर्तिम् अर्पयन्तीत्या अर्पयन्ति यः ताः विद्वान् प्रसत्पतीति प्रसत्पतिना सदसि आर्तिम् एति ऋच्छति नमः अग्नये मखघ्न इति मखाघ्ने इति आह एताः वै देवता आह सदसि आर्तिम् एति अर्पयन्ति ताः यः एवं विद्वान् प्रसर्पतीति प्रसर्पतिना सदसि आर्तिम् एति ऋच्छति दृढे इति स्थः शिथिरे इति समीचि इति मा अगंहसः पातम् सूर्यः मा देवः दिव्यात् अगंहसः पातु वायुः अन्तरिक्षात् अग्निः पृथिव्याः यमः पितृभ्य इति पितृभ्यः सरस्वती मनुष्येभ्यः देवी इति द्वारौ मा समिति ताप्तं नमः सदसे नमः सदसः पतये नमः सखीनां पुरोगाणामिति पुरः गानां चक्षुषे नमः दिवे नमः पृथिव्यै अहे दैधिषव्या उदिति अतः तिष्ठ अन्यस्य सदने सीदायः अस्पत् पाकतर इति पाकतरः उदिति निवत इति निवतः उदिति उद्वत इत्युतवतः च गेशं पातं मा द्यावा पृथिवी इति द्यावा पृथिवी अद्य अह्नः सदः वै प्रसर्पन्तमिति प्रसर्पन्तं पितरः अनुप्रेति सर्पन्ति ते एनम् ईश्वराः हिगंसितोः सदः प्रसर्प्येति प्रसृप्य दक्षिणार्धमिति दक्षिणा अर्धं परेति ईक्षेत एति अगन्ता पितरः पितृमानिति पितृमान् अहं युष्माभिः भूयासं सुप्रजस इति सुप्रजसः मया यूयं भूयास्त इति तेभ्यः एव नमस्कृत्येति नमः कृत्य सदः प्रेति सर्पति आत्मनः अनार्त्यै भक्ष एति हि मा एति विष दीर्घायुत्वायेति दीर्घायुत्वाय शन्तनुत्वायेति शन्तनुत्वाय राजः पोषाय वर्चसे सुप्रजास्त्वायेति सुप्रजाः त्वाय एति हि वसो इति पुरो वसो इति पुरः वसो प्रियः मे हृदः असि अश्विनो त्वा बाहुभ्यामिति बाहुभ्यां सख्यासं नृचक्षसमिति नृचक्षसं त्वा देवा सोम सुचक्षा इति सुचक्षा आह अवेति खेशं मन्द्रा
अभिभूतिरित्यभिभूतिः केतुः यज्ञानां वाक् जुषाणा सोमस्य तृप्यतो मन्द्रा स्वर्पाचीतिषु अर्वाची अदितिः अनाहतशीर्ष्णीत्यनाहतशीर्ष्णी वाक् जुषाणा सोमस्य तृप्यतो एति विश्वचर्षण इति विश्वाचर्षणे शम्भूरिति शम्भूः मयो भूरिति मयः भूः. ஓம் ஸ்ரீ பத்மாவதி தேவியே நமः. திருச்சானூரிலிருந்து நேரடி ஒளிபரப்பில் பத்மாவதி தாயாருடைய திருக்கல்யாண மகோத்சவத்திலே ரக்ஷா பூஜை ரக்ஷாபந்தன கைங்கரியத்தை தொடர்ந்து இப்பொழுது மகா சங்கல்பம் கன்னியாதானம் கைங்கரியங்களை செவித்து கொண்டிருக்கிறோம். பெற்றோர்கள் தன்னுடைய மகளை ஒரு வரனுக்கு கைப்பிடித்து சாலங்குருத்த கன்னியாதானம் செய்து அதன் பிறகு அவர்களுடைய வீட்டிற்கு அனுப்புவார்கள். அதேபோல் இங்கே பத்மாவதி தாயாருடைய பெற்றோர்களான ஆகாசராஜன் தரணி தேவியின் சார்பாக அர்ச்சக சுவாமி இந்த சாலங்கிருத்த கன்னியாதான கைங்கரியத்தை ஸ்ரீனிவாசனுடைய திருவடிகளை ஜலத்தால் அலம்பி க்ஷீரத்தால் அலம்பி அதன் பிறகு சாலங்கிருத்த கன்னியாதான கைங்கரியங்களை செய்து கொண்டிருக்கிறார். அந்த பத்மாவதி தேவியை கரம் பிடிப்பதற்காக ஸ்ரீனிவாசனும் இங்கே எழுந்தருளி நிரந்தரமாக தங்கியிருக்கிறார். இந்த சாலங்கிருத்த கன்னியாதானம் என்பது 7 தலைமுறைகளுக்கான பிரவரைகளை கூறி 21 தலைமுறைகளுக்கு மோட்சத்தை அளிக்கும் ஒரு கைங்கரியம். அப்படி அந்த சாலங்கிருத்த கன்னியாதான கைங்கரியத்தை சேவித்தோம். मा मे एहार्दि त्विषा वधीः वृषणे शुष्माया आयुषे वर्चसे वसुमद्गणस्येति वसुमद्गणस्य सोमा देवा ते मतिविद इति मतिविदः प्रातः सवनस्येति प्रातः सवनस्य गायत्र छन्दस इति गायत्रा छन्दसः इन्द्रपीतस्येति इन्द्रापीतस्य नराशगंसपीतस्येति नराशगंसपीतस्य पितृपीतस्येति पितृपीतस्य मधुमत इति मधुमतः उपहूतस्येत्युपहूतस्य उपहूत इत्युपहूतः भक्षयामि रुद्रवद्गणस्येति रुद्रवद्गणस्य सोमा देवा ते मतिविद इति मतिविदः माध्यन्दिनस्य सवनस्य त्रिष्टुप्छन्दस इति त्रिष्टुप्छन्दसः इन्द्रपीतस्येति इन्द्रपीतस्य नराशगंसपीतस्येति नराशगंसपीतस्य पितृपीतस्येति पितृपीतस्य मधुमत इति मधुमतः उपहूतस्येत्युपहूतस्य उपहूत इत्युपहूतः भक्षयामि आदित्यवद्गणस्येत्यादित्यवत् गणस्य सोमा देवा ते मतिविद इति मतिविदः तृतीयस्य सवनस्य जगति छन्दस इति जगति छन्दसः इन्द्रपीतस्येति इन्द्रपीतस्य नराशगंसपीतस्येति नराशगंसपीतस्य पितृपीतस्येति पितृपीतस्य मधुमत इति मधुमतः उपहूतस्येत्युपहूतस्य उपहूत इत्युपहूतः भक्षयामि एति प्यायस्व समिति एतु ते विश्वतः सोमा वृष्णियं भवाजस्य संगथ इति संगथे हिन्वा मे गात्रा हरिव इति हरिवः गणान् मे वीति तीतृषः शिवः मे सप्तऋषीनिति सप्तऋषीन् उपेति तिष्ठस्व मा मे अवाङ् नाभिम् अतीति गाः अपामा सोमम् अमृता आह अभूमा अदर्श्मा ज्योतिः अविदामा देवान् किम् अस्मान् कृणवत् अरातिः किम् ऊर्ध्वूर्तिः अमृतामर्त्यस्य यत् मे आत्मनः मिन्दा अभूत् अग्निः तत् पुनः एति अहाः जातवेदा इति जातवेदाः विचर्षणिरिति विचर्षणिः पुनः अग्निः चक्षुः अदात् पुनः इन्द्रः बृहस्पतिः
पुनः मे अश्विना युवं चक्षुः एति धत्तम् अक्ष्योः इष्टयजुष इति इष्टायजुषः ते देव सोम स्तुतस्तोमस्येति स्तुता स्तोमस्य शस्तोक्थस्येति शस्तोक्थस्येति शस्त उक्थस्य हरिवत इति हरिवतः इन्द्रपीतस्येति इन्द्रपीतस्य मधुमत इति मधुमतः उपहूतस्येत्युपहूतस्य उपहूत इत्युपहूतः भक्षयामि आपूर्य इत्या आपूर्या आस्था एति मा आपूरयत प्रजयेति प्रजया च धनेन च एतत् ते एतत ये च त्वाम् अन्विति एतत् ते पितामह प्रपितामहेति प्रपितामह ये च त्वाम् अन्विति अत्र पितरः यथा भागमिति यथा भागम् मन्दध्वम् नमः वः पितरः रसाय नमः वः पितरः शुष्माय नमः वः पितरः जीवाय नमः वः पितरः स्वधाय इति स्वाधायै नमः वः पितरः मन्यवे नमः वः पितरः घोराय पितरः नमः वः ये एतस्मिन् लोके स्था युष्मान् ते अन्विति ये अस्मिन् लोके मां ते अन्विति ये एतस्मिन् लोके स्थ यूयं तेषां वसिष्ठाः भूयास्त ये अस्मिन् लोके अहं तेषां वसिष्ठः भूयासम् प्रजापत इति प्रजापते एनात्वत् एतानि अन्यः विश्वा जातानि परीतिता बभूव यत्कामा इति यत् कामाः ते जुहुमः तत् नः अस्तु वयं स्यामा पतयः रयीणाम् देवकृतस्येति देवाकृतस्य एन सह अवयजनमित्यवयजनम् असि मनुष्यकृतस्येति मनुष्याकृतस्य एन सह अवयजनमित्यवयजनम् असि पितृकृतस्येति पितृकृतस्य एन सह अवयजनमित्यवयजनम् असि अप्स्वित्यपूसो धौतस्य सोमा देवा ते एन्द्रभिरितिन्द्रिभिः सुतस्य इष्टयजुष इति इष्टायजुषः स्तुतस्तोमस्येति स्तुता स्तोमस्य शस्तोक्थस्येति शस्त उक्थस्य यः भक्षः अश्वसनिरित्यश्वासनिः यः गोसनिरिति गोसनिः तस्य ते पितृभिरिति पितृभिः भक्षं कृतस्येति भक्षं कृतस्य उपहूतस्येत्युपहूतस्य उपहूत इत्युपहूतः भक्षयामि महीनां पयः असि विश्वेषां देवानां तनूः ऋध्यासम् अद्य पृषतीनां ग्रहं पृषतीनां ग्रहः असि विष्णोः हृदयम् असि एकम् इशा विष्णुः त्वा अनुवीति चक्रमे भूतिः दग्धा घृतेन वर्धताम् तस्य मा इष्टस्य वीतस्य द्रविणम् एति गम्यात् ज्योतिः असि वैश्वानरं पृश्नियै दुग्धं यावती इति द्यावा पृथिवी इति द्यावा पृथिवी महित्वेति महित्वात् यावत् च सप्त सिन्धवः वितस्थुरिति वीतस्थुः तावन्तम् इन्द्राते ग्रहं सह ऊर्जा गृह्णामि अस्तृतम् यत् कृष्णशकुन इति कृष्णशकुनः पृषदाज्यमिति पृषत् आज्यम् अवमृषेदित्यवमृषेत् शूद्राः अस्य प्रमायुका इति प्रमायुकाः स्युः यत् श्वान् अवमृषेदित्यवमृषेत् चतुष्पाद इति चतुः पादः अस्य पशवः प्रमायुका इति प्रमायुकाः स्युः यत् स्कन्दे एत यजमानः प्रमायुक इति प्रमायुकः स्यात् पशवः वै पृषदाज्यमिति पृषत् आज्यम् पशवः वै एतस्य स्कन्दन्ति यस्य पृषदाज्यमिति पृषत् आज्यम् स्कन्दति यत् पृषदाज्यमिति पृषत् आज्यम् पुनः गृह्णाति पशून् एव अस्मै पुनः गृह्णाति प्राण इति प्राणः वै पृषदाज्यमिति पृषत् आज्यम् प्राण इति प्राणः वै एतस्य स्कन्दति यस्य पृषदाज्यमिति पृषत् आज्यम् स्कन्दति यत् पृषदाज्यमिति पृषत् आज्यम् पुनः गृह्णाति प्राणमिति प्राणम् एव अस्मै पुनः गृह्णाति हिरण्यम् अवधायेत्यवधाय गृह्णाति अमृतं वै हिरण्यम् प्राण इति प्राणः पृषदाज्यमिति पृषत् आज्यम् अमृतम् एव अस्य
प्राण इति प्राणे दधाति शतमानमिति शतमानं भवति शतायुरिति शता आयुः पुरुषः शतेन्द्रिय इति शत इन्द्रियः आयुषि एव इन्द्रिये प्रतीति तिष्ठति अश्वम् अवेति घ्रापयति प्राजापत्य इति प्राजापत्यः वै अश्वः प्राजापत्य इति प्राजापत्यः प्राण इति प्राणः स्वात् एव अस्मै योनेः प्राणमिति प्राणं निरिति मिमीते एवीति वै एतस्य यज्ञः छिद्यते यस्य पृषदाज्यमिति पृषत् आज्यं स्कन्दति वैष्णव्या च पुनः गृह्णाति यज्ञः वै विष्णुः यज्ञेन एव यज्ञं समिति तनोति देवा सवितः एतत् ते प्रेति आह तत् प्रेति च सुवा प्रेति च यजा बृहस्पतिः ब्रह्मा आयुष्मत्याः ऋचः मा आगाता तनूपादिति तनूपात् साम्नः सत्याः वः आशिष इत्या आशिषः सन्तो सत्याः आकूतय इत्याकूतयः ऋतं च सत्यं च वदता स्तुता देवस्य सवितुः प्रसव इति प्रसवे स्तुतस्य स्तुतम् असि ऊर्जं मह्यं स्तुतं दुहाम् एति मा स्तुतस्य स्तुतं गम्यात् शस्त्रस्य शस्त्रम् असि ऊर्जं मह्यं शस्त्रं दुहाम् एति मा शस्त्रस्य शस्त्रं गम्यात् इन्द्रियावन्त इति इन्द्रियावन्तः वनामहे धुक्षीमहि प्रजामिति प्राजाम् इशं सा मे सत्या आशीरित्या आशीः देवेषु भूयात् ब्रह्मवर्चसमिति ब्रह्मवर्चसं मा एति गम्यात् यज्ञः बभूव सः एति बभूव सः प्रेति जज्ञे सः वावृधे सः देवानाम् अधिपतिरित्यधिपतिः बभूव सः अस्मान् अधिपति नित्यधिपतिन् करोतु वयं स्यामापतयः रयीणां यज्ञः वा वै ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयोपसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागिस्तेजस्वानातपग्गिस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
మప నిస నిస రే మప ని నిస చూపులు చూపులు మీకు సూసకము బాసికము ఊపచన్ను గొప్పలివి భూజగుండలు చూపులు చూపులు మీకు సూసకము బాసికము ఊపచన్ను గొప్పలివి భూజగుండలు తీపుల మోవితేనెలు తీరని మధుపర్కములు తీపుల మోవితేనెలు తీరని మధుపర్కములు దాపుగా పెండ్లి ఆడరయ్యా తగుదగు మీకును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదెనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదెనేము పాడెదమిదెనేము మాటలు మీకిద్దరికి మదన మంత్రములు మేటి తలబాలు మీలో మించు నవ్వులు మాటలు మీకిద్దరికి మదన మంత్రములు మేటి తలబాలు మీలో మించు నవ్వులు కాటమైన పులకలు కప్పుర వసంతాలు కాటమైన పులకలు కప్పుర వసంతాలు నీటున పెండ్లి ఆడరయ్యా నెరవేరే మీకును లక్ష్మి కళ్యాణము లీలతో పాడెదమిదెనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదెనేము పాడెదమిదెనేము కౌగిలి కౌగిలి మీకు కందువ పెండ్లి చవికే పాగిన కోరికలే పావకోళ్ళు కౌగిలి కౌగిలి మీకు కందువ పెండ్లి చవికే పాగిన కోరికలే పావకోళ్ళు ఆగిన శ్రీ వెంకటేశ అలమేల్ మంగ నీవు ఆగిన శ్రీ వెంకటేశ అలమేల్ మంగ నీవు వీగక పెండ్లి ఆడవయ్యా వేడుకాయ మీకును లక్ష్మి కళ్యాణము లీలతో ఆడెదమిదెనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మి కళ్యాణము లీలతో ఆయుష్మత్యాః రుచః మా ఆగాత తనూపాదితి తనూపాత్
साम्नः सत्याः वह आशिष इत्या आशिषः सन्तो सत्याः आकूतय इत्याकूतयः ऋतं च सत्यं च वदता स्तुता देवस्य सवितुः प्रसव इति प्रसवे स्तुतस्य स्तुतम् असि ऊर्जं मह्यं स्तुतं दुहाम् एति मा स्तुतस्य स्तुतं गम्यात् शस्त्रस्य शस्त्रम् असि ऊर्जं मह्यं शस्त्रं दुहाम् एति मा शस्त्रस्य शस्त्रं गम्यात् इन्द्रियावन्त इति इन्द्रियावन्तः वनामहे धुक्षीमहि प्रजामिति प्रजाम् इषं सा मे सत्या आशीरित्या आशीः देवेषु भूयात् ब्रह्मवर्चसमिति ब्रह्मवर्चसं मा एति गम्यात् यज्ञः बभूवसः एति बभूवसः प्रेति जज्ञे सः वावृधे ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्या प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सत्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ తమ్మి ఇంట నలరు కొమ్మ తల్లడించి నీకే తల వంచి నీరి కింద పులకించి నీరమణుండు నీరిలోన తల్లడించి నీకే తల వంచి నీరి కింద పులకించి నీరమణుండు గోరికొన చెమరించి కోపమే పచరించి గోరికొన చెమరించి కోపమే పచరించి సారెకు నీ అలుకయిటే సాలించవమ్మ గోరికొన చెమరించి కోపమే పచరించి సారెకు నీ అలుకయిటే సాలించవమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ తమ్మి ఇంట నలరు కొమ్మ నీకుగానే చెయ్యి చాచి నిండా కోపము రేచి మేకొని నీ విరహాన మేను వెంచి నీకుగానే చెయ్యి చాచి నిండా కోపము రేచి మేకొని నీ విరహాన మేను వెంచి ఈ కడాకడి సతుల హృదయమే పెరరేచి ఈ
కడాకడి సతుల హృదయమే పెరరేచి ఆకుమడి చీయనైన ఆనతీయవమ్మ. ఈ కడాకడి సతుల హృదయమే పెరరేచి ఆకుమడి చీయనైన ఆనతీయవమ్మ. అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింట నలరు కొమ్మ ఓయమ్మ. అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింట నలరు కొమ్మ తమ్మిగింట నలరు కొమ్మ.
सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ